विशति मम गात्राणि मुखं च परिशुष्यति वेपथुश्च शरीरे मे रोमहर्षश्च जायते गाण्डीवं श्रंसते हस्तात् त्वक्चैव परिलह्यते न च शक्नोम्यवस्थातुं भ्रमतीव च मे मनः निमित्तानि च पश्यामि विपरीतानि केशव न च श्रेयो न पश्यामि हत्वा स्वजनमाहवे न काङ्क्षे विजयं कृष्ण न च राज्यं सुखानि च किन्नो राज्येन गोविन्द किं भोगैर्जीवितेन वा ये सामर्थ्ये काङ्क्षितं नो राज्यं भोगाः सुखानि च तैमेव स्थिता युद्धे प्राणास्त्यक्पाधनानि च आचार्याः पितरः पुत्रास्तथैव च पितामहाः मातुलाः श्वशुराः पौत्राः श्यालाः सम्बन्धिनस्तथा एतान् हन्तुमिच्छामि धृतोऽपि मधुसूदन अपि त्रैलोक्यराज्यस्य हेदः किन्नु महीकृते निहत्य धातराष्ट्रान्नः कापेति स्याज्जनार्दन पापमेवाश्रयेदस्मान् हत्वैतानाततायिनः वयं हन्तुं धातराष्ट्रान् स्वबान्धवान् भजनं हि कथं हत्वा सुखिनः स्याम माधव यप्येतेन पश्यन्ते लोकोपहतचेतसः कुलक्षयकृतं दोषं मित्रद्रोहे च पातकम् तन्ममेयमस्माभिः आपादस्मान् निवर्तितुम् कुलक्षयकृतं दोषं प्रपश्यद्भिर्जनार्दन कुलधर्माः सनातनाः धर्मे नष्टे कुलं कृष्ण अधर्माभिभवत्युत अधर्माभिभवत् कृष्ण प्रदुष्यन्ति कुलस्त्रियः त्रेषु दुष्टासु वार्ष्णेय जायते वर्णसङ्करः सङ्करो नरकायैव कुलज्ञानां कुलस्य च पतन्ति पितरो ह्येषां लुप्तपिण्डोदकक्रियाः दोषैरेतैः कुलज्ञानां वर्णसङ्करकारकैः उत्साद्यन्ते जातिधर्माः कुलधर्माश्च शाश्वताः उत्सन्नकुलधर्माणां मनुष्याणां जनार्दना नरके नियतं वासो भवतीत्यनुशुश्रुमा यद्राज्यसुखलोभेन हन्तुं स्वजनमुद्यताः धार्तराष्ट्रारणे हन्युस्तन्मे क्षेमतरं भवेत् एवमुक्त्वार्जुनः सङ्घे रथोपस्थ उपाविशत् ॐ तत्सदिति श्रीमद्भगवद्गीता सोपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे अर्जुनविषादयोगो नाम प्रथमोऽध्यायः अथ तृतीयोऽध्यायः सञ्जय उवाच विषीदन्तमिदं वाक्य उवाच मधुसूदनः पुरस्ताकश्मलमिदं विषमे समुपस्थितम् क्लैप्यं मास्मगमः पार्थ नैतत्त्वय्युपपद्यते अर्जुन उवाच ऋषभिः प्रतियोत्स्यामि पूजार्हा मधुसूदन पार्थकामांस्तु गुरूनिहैव पुञ्जीय भोगान् रुधिरा प्रदिग्धान् यद्वा
यच्छ्रेयस्यान्निश्चितं ब्रूहि तन्मे शेषास्तेऽहं चाधिमात्मा प्रपन्नम् गहे प्रपश्यामि ममापनुद्यात् यच्छोकमुच्छोषणमिन्द्रियाणाम् अवाप्य भूमावसपात्मवृद्धं राज्यं सुरारामपि चाधिपत्यम् सञ्जय उवाच एवमुक्त्वा ऋषिकेशं गुडाकेशः परन्तपा नयोत्सैति गोविन्द भुक्त्वा तूष्णीं बभूवः तमुवाच ऋषिकेशः प्रहसन्निव भारत सेनयोरुभयोर्मध्ये विषीदन्तमिदं वचः श्रीभगवानुवाच अशोच्यायन्वशोचस्त्वं यज्ञावादमुष्टभाससे तदा सूनगतात्मुष्ट नानुशोचन्ति पण्डिताः न त्वेवाहं जातुनासन् तत्त्वन्येवेदराधिकाः तथैव न भविष्यामः सर्वे वयमतः परम् देहिनोऽस्मिन् यथा देहे कौमारं यौवनं जरा तथा देहान्तरप्राप्तिर्धीरस्तत्र न मुह्यते मात्रा स्पर्शास्तु कौन्तेय शीतोष्णसुखदुःखदाः आगमापायिनो नित्यास्तांस्तथैव तांस्तितिच्छस्व भारत यं विलव्यतयन्त्येते पुरुषं पुरुषर्षभा समदुःखः सुखं धीरं स्वामृतत्वाय कल्पते नाशतो विद्यते भावो नाभावो विद्यते ततः उभयोरपि दृष्टान्तस्मनयोस्तत्त्वदर्शिभिः अमयाशु तद्विद्धि येन सर्वमिदं ततम् विनाशमव्ययस्याद्य न कश्चित् कर्तुमर्हति अन्तान्तैने देहा नित्यस्योक्ताः शरीरिणः अनाशिना प्रमेयस्य तस्माद्युध्यस्व भारत य एनं वेत्ति हन्तारं यश्चैनं मन्यते हतम् उभौतो न विजानीतो नायं हन्ति न हन्यते न जायते नीयते वा कदाचिन्नायं भूत्वा ममिता न भूयः अजो नित्यशाश्वतोऽयं पुराणो न हन्यते हन्यमाने शरीरे वेदाविनाशिनं नित्यं य एनमजमव्ययम् कथं स पुरुषः पार्थ गन्धादयति हन्तिकम् वासांसजीर्णानि यथा विहाय नवानि गृह्णाति नरोपराणि तथा शरीराणि विहाय जीर्णा यज्ञानि संयाति नवानि देहि नैनं छिन्दन्ति शस्त्राणि नैनं दहति पावकः न चैनं क्लेदयन्त्यापो न शोषयति मारुतः अच्छेद्यो यमदाह्यो य मक्लेद्यो शोष्य एव च हेद्यः सर्वगतस्थाणु न चलोऽयं सनातनः व्यक्तोऽयमचिन्त्यो य ममिकार्यो यमुच्यते तस्मादेवं विदित्वैनं नानुशोचितुमर्हसि अथ चैनं नित्यजातं नित्यं वा मन्यसे ऋतम् तथापि त्वं महाबाहो नैवं शोचितुमर्हसि जातस्य हि ध्रुवोर्मृत्यो ध्रुवं जन्ममृतस्य च तस्मादपरिहार्येऽर्थे न त्वं शोचितुमर्हसि अव्यक्तादीनि भूतानि व्यक्तमध्यानि भारत अव्यक्तनिधनान्येव तत्र का परिदेवना आश्चर्यमत्पाश्यति नास्तिरेण आश्चर्यमत्पदति तैव चान्यः आश्चर्यवच्चैनमन्यः शृणोति श्रुत्वापेनं वेद न चैव कश्चित् देहि नित्यमध्येयं देहे सर्वस्य भारत तस्मात् सर्वाणि भूतानि न त्वं शोचितुमर्हसि सर्वमपि चावेक्ष्य नैनं पितुमर्हसि धर्म्याद्धियुद्धात्रेयोऽन्यत् क्षत्रियस्य न विद्यते यत्र क्षया चोपपन्नं स्वर्गद्वारमपावृतम् सुखिनः क्षत्रियाः पाता लभन्ते युद्धमीदृशम् अथ चेत्त्वमिमं धर्म्यं सञ्जामं न करिष्यसि ततस्वधर्मं कीर्तिं च हित्वा पापमवाप्स्यसि कीर्तिं चापि भूतानि तथैच्छन्ति ते व्यया सम्भावितस्य च कीर्तिर्मरणादतिरिच्यते मया गृणातु परतं पश्यन्ते त्वां महा
येषां च त्वं बहुमतो भूत्वा यास्यसि लाघवम् निन्दन्तस्तव सामर्थ्यं ततो दुःखतरन्नु किम् तस्मादुत्तिष्ठ कौन्तेय युद्धाय कृतनिश्चयः ततो युद्धाय युज्यस्व नैवं पापमवाप्स्यसि बुद्ध्या युक्तो यया पार्थ कर्मबन्धं प्रहास्यति स्वल्पमप्यस्य धर्मस्य त्रायते महतो भयात् बहुशाखा ह्यनन्दाश्च बुद्धयो व्यवसायिनाम् वेदवादरताः पार्थ नान्यदस्तीति वादिनः धिया विशेषबहुलां भोगैश्वर्यगतिं प्रति व्यवसायात्मिका बुद्धिरेके समादो न विधीयते निर्बन्धो नित्यसत्त्वस्थो निर्योगक्षेम आत्मवान् तावान् सर्वेषु वेदेषु ब्रह्मणस्य विधानतः मा कर्मफलहेतुर्भूर्मा ते सङ्गोऽस्मकर्मणि बुद्धौ शरणमन्विच्छ कृपणा फलहेतवः बुद्धिर्भूयः बुद्धिसुकृतमुच्यते तस्मात् योगाय युज्यस्व योगः कर्मसु कौशलम् कर्मजं बुद्धियुक्तानि फलं त्यक्त्वा मनीषिणः जन्मबन्धविनिर्मुक्ताः पदं गच्छन्त्यनामयम् यदा ते मोहकलिलं बुद्धिर्व्यतिकरिष्यते तदा गन्तादिनिर्वेदं श्रोताभ्यस्य श्रुतस्य